आजच्या व्हिडिओमध्ये आपण ऋणमोचन महागणपती स्तोत्रं या स्तोत्राचा पाठ करणार आहोत हे गणपतीचे अत्यंत प्रभावी व दुर्मिळ स्तोत्र मानले जाते हे स्तोत्र वाचल्याने जपल्याने किंवा नित्य पठन केल्याने साधकाला जीवनातील ऋण कर्ज आर्थिक अडचणी व्यवसायातील तोटा नोकरीतील अडथळे इत्यादी अडचणी दूर होतात असे शास्त्रात वर्णन आलेले आहे चला तर सुरू करूयात ऋणमोचन महागणपती स्तोत्र श्री गणेशायन अस्य ओम ऋणमोचन महागणपती मंत्रस्य भगवान् शुक्राचार्यऋषिः ऋणमोचनगणपतिर्देवता ऋणमोचनार्थे जपे विनियोगः ॐ स्मरामि देवदेवेशं वक्रतुण्डं महाबलम् महाविघ्नहरं सौम्यं नमामि ऋणमुक् ये महागणपतिं देवं महासत्वं महाबलम् महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तम् एकब्रह्मसनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णम् शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पैः पूज्यमानं नमामि ऋणमुक्तये पिताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पैप्पूज्यमानं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पैप्पूज्यमानं नमामि ऋणमुक्तये सर्वाम्बरं सर्ववर्णम् सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये यपठे तृणहरस्तोत्रम् प्रातःकाले शुचिर्नरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति इति श्रीब्रह्माण्डपुराणे ऋणमोचनमहागणपतिस्तोत्रं सम्पूर्णम् कुण्डलिका वरदा हरिविठल श्रीज्ञानदेव तुकारां पण्ढरीनाथ भगवान् की जय मऊली ज्ञानीश्वर महाराज की जय जगदुरु तुकार महाराज की जय वरद विनायक भगवान की जय